श्री राधा कृपा कटाक्ष स्तोत्र। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसुनुसङ्गते कदा करिष्यसि मां कृपा कटाक्षभाजनम्। अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालज्वालपल्लव प्रभारुणानि कोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपा कटाक्षभाजनम्। अनङ्गरङ्गमङ्गल प्रसङ्गभङ्गुरभ्रुवा सुविभ्रम ससम्भ्रम दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतनन्दनन्दने कदा करिष्यसि मां कृपा कटाक्षभाजनम्। तडित् सुवर्ण चंपक प्रदीप्त गौरविग्रहे मुख प्रभा परास्त कोटि शारदेन्दुमण्डले विचित्र चित्र संचरच्चकोरशावलोचने कदा करिष्यसि मां कृपा कटाक्षभाजनम्। मदोन्मदाति यौवने प्रमोदमानमणिते प्रियानुरागरञ्जिते कलाविलासपणिडते अनन्यधन्यकुञ्जराजकामकेलिकोविदे कदा करिष्यसि मां कृपा कटाक्षभाजनम्। अशेष हाव भाव धीर हीरहार भूषिते प्रभूत शात कुंभ कुंभ कुमिभ कुंभ सुस्तनी प्रशस्त मंद हास्य चूर्ण पूर्ण सौख्य सागरे कदा करिष्यसि मां कृपा कटाक्ष भाजनम्। मृणालबालवल्लरी तरङ्गरङ्गदोलते लतागलास्य लोलनीललोचनावलोकने ललल्लुलमीलन्मनोज्ञमुग्धमोहनाश्रये कदा करिष्यसि मां कृपा कटाक्षभाजनम्। सुवर्णमालिकाञ्चिते त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधियति सलोलनीलकुन्तले प्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपा कटाक्षभाजनम्। नितम्बबिम्बलम्बमान पुष्पमेखलागुण प्रशस्तरत्नकिङ्कणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिकावरोह शोभगोरुके कदा करिष्यसि मां कृपा कटाक्षभाजनम्। अनेक मन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्वणातिग विलोल हेमवल्लरी विडमिब्बचारु चङ्कमे कदा करिष्यसि मां कृपा कटाक्ष। अनंत कोटि विष्णुलोक नम पदं जाचिते। हिमादिजा पुलोमजा विरंचि जावर प्रदे। अपार सिद्धि हृदि दिग्ध सत्पदांगुली नखे। कदा करिष्यसि मां कृपा कटाक्ष भाजनम्। मखेश्वरी क्रियेश्वरी स्वरेश्वरी सुरेश्वरी त्रिवेद भारतीयश्वरी प्रमाण शासनेश्वरी। रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तु ते। इतीदमद्भुतस्तपं निशम्य भानुननि दनी करोतु सन्ततं जनं कृपा कटाक्ष भाजनम्। भवेत्तादैव सञ्चित त्रिरूपकं मनाशनं लभेत्तादव्रजेन्द्र सूनु मण्डल।